अस्तु यथाक्रमं वयं प्रार्थना श्लोकैः आरभामहे। ओम वक्रतुंड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। अस्तु सर्वेभ्यो धन्यवादः, स्वागतं च अस्मिन् वर्गे। अद्य वयं प्रायः बहवः जनाः आगन्तुं न शक्तवन्तः यतः अहं समयपरिवर्तनं कारितवान्। अस्तु, परन्तु अद्य एकं विषयं वयं पठामः। अस्माकं पुस्तके बहवः प्रहेलिकाः सन्ति। वयं काश्चन प्रहेलिकाः कृतवन्तः, परन्तु इतोपि बहवः सन्ति, अतः वयम् इदानीं ताः कुर्मः। एकनिमिषम्, अहं मम स्क्रीन् शेर् करोमि। अत्र एकनिमिषम्, अस्तु स्वागतं शैलजा महोदय अपि च भाग्या महोदय, नमस्काराः इदानीम्। अस्तु अत्र नमस्ते, मम दृश्यं दृश्यते इति चिन्तयामि। अस्तु, अत्र उत्तराणि अपि दत्तानि सन्ति, प्रायः किमपि कृत्वा उत्तराणि छादयामि, एवं किमपि कुर्मः। अस्तु, प्रायः भवन्तः काश्चन प्रहेलिकाः पूर्वमेव दृष्टवन्तः स्युः, तथा अस्माकं कक्षासु अपि वयं काश्चन कृतवन्तः, परन्तु इदानीं सर्वाः प्रहेलिकाः कुर्मः। अस्तु, इदानीं वयं किं कुर्मः, एकः अस्तु कोऽपि अथवा कापि एतद् पठतु, एतद् पठित्वा तस्य कः अर्थः इति वदन्तु, तदनन्तरं प्रहेलिकायाः समाधानम् अथवा उत्तरं किं भवेत् इति वयं सर्वे चर्चां कुर्मः। अस्तु, इदानीं हेमा महोदय, भवती कृपया आरम्भं करोति वा? पर्वताग्रे रतो याति भूमौ तिष्ठति सारथिः चलते वायुवेगेन पदमेकं न गच्छति। अत्र उक्तं पर्वतस्य पुरतः एको रथः अस्ति, वो रथः चलति, वो सारथि भूमौ तिष्ठति, रथः वेगं चलति, परन्तु एकं पदमपि अग्रे न गच्छति। अस्तु, अत्र पर्वताग्रे इत्युक्ते अग्रे इत्यस्य अस्मिन् सन्दर्भे अर्थः तु शिखरे इति चिन्तयामि, शिखरे शिखरे, ओके, पर्वताग्रे। अस्तु, इदानीं अस्तु अर्थः ज्ञातः। अत्र एकम् अहं वक्तुम् इच्छामि, पश्यन्तु अत्र
चलते वायुवेगेन इति उच्यते अत्र प्रायः चल धातुः परस्मैपदी धातुः अस्ति अतः चलति इति रूपं स्यात् चलति परन्तु चलते इति अस्ति एतादृशेषु एतादृशानां प्रयोगानां किं नाम कर्तृप्रत्ययः न वा महोदय चलत् इति प्रातिपदिकं न वा परन्तु का विभक्तिः चलते चलते तत्र अपि तृतीया विभक्तिः न भवति किल चलन् चलन्तौ चलन्तः चलतं चलन्तं चलन्तौ चलतः चलते तृतीया विभक्ति परन्तु चलता एव भवति किल चलता अनन्तरं चलद्भ्यां चलद्भिः चलता अस्तु आम् परन्तु अत्र तु क्रियापदरूपेण एव प्रयुज्यते वायुवेगेन चलते इति अस्तु इदानीम् अस्माकं आर्षप्रयोगः सम्यक् भारतदेशस्य किं मोटो अथवा तत् संस्कृते कथं वक्तव्यम् इति न जानामि परन्तु सत्यमेव जयते इति अस्ति किल तत्रापि जयते इति आगच्छति न तु जयति यद्यपि अत्र वेदवाक्यम् अस्ति अतः तत्र समीचीनमेव एवं वा अस्तु अस्तु उपनिषत्तः आगतम् ओ उपनिषत्तः आगतम् ओ एवम् अस्तु अहं तत् न ज्ञातवान् एकनिमिषम् अत्र अत्र पश्यन्तु जि जय् अत्र परस्मै पदम् इति उच्यते तथापि एवं प्रयोगाः सन्ति यत् हेमा महोदय उक्तवती एतादृशानां प्रयोगानां नाम आर्षप्रयोगाः इति आर्ष नाम ऋषिः ऋषयः तेषाम् इति बिलाङ्गिङ्ग् टु द ऋषीस् इति वस्तुतः परस्मै आत्मने अहं पूर्वम् उक्तवान् अर्थभेदः अपि अस्ति वस्तुतः परन्तु गच्छता कालेन सः अर्थभेदः लुप्तः अभवत् इदानीं तु अर्थभेदः कोऽपि नास्ति महर्षिणा पाणिनीना अष्टाध्यायी नाम व्याकरणं रचितं तस्मिन् समये प्रत्येकं धातोः किं रूपं प्रयुज्यते तदवलम्ब्य प्रायः धातुपाठः इति लिखितः आसीत् परन्तु तस्मात् पूर्वं अट् दट् टैम् वाट् वास् वर्नाक्युलर् यूसिङ्ग् दट् दे मे हाव् क्लासिफैड् that this is Atmane Parasmai. Parantu Prachineshu Kaleshu Prayaha Pratyekam Dhatoho Parasmai Padi Rupani Api Santi Atmane Padayapi Rupani Asan. Prayaha Vayamna Jani Maha. Ataha Evam Arsha Prayogaha Idanim Udaharanatam Ramayanam. Ramayanam Prayaha Ashtadhyayaha Purvam Rachitam Asit. Evam Vayam वयम् अङ्गीकुर्मः चेत् तर्हि ते प्रयोगाः तु सम्यक् एव यद्यपि अष्टाध्यायी इत्यस्य अनुसारेण ते असम्यक् इति भाति परन्तु ते सम्यक् एव यतः पूर्वमेव तेषां प्रयोगाः आसन् अतः आर्षप्रयोगाः ऋषीणां प्रयोगाः इति उच्यते इदानीमपि केचन पण्डिताः आर्षप्रयोगान् कुर्वन्ति एव इट् इस् नाट् दट् यु शुड् नेवर् यूस् आर् एनिथिङ्ग् कर्तुं शक्यते प्रायः इदानीं लभेत् इति बहुत्र जनाः वदन्ति लभेत् प्रायः लभ् इति धातुः
आत्मने पदी इति इत्यस्मात् लभेत इति विधिलिंग रूपं भवेत् परंतु जनाः वदन्ति लभेत् तदपि सम्यक् एव अस्तु अस्तु हेमा महोदय एतस्य एतस्याः प्रहेलिकायाः समाधानं किम् अथवा उत्तरं किम् अहं पूर्वमेव पठितवती अस्तु अस्तु कुम्भार व्हाट डू यू कॉल अ पॉटर कुम्भार कुम्भकार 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 से चक्रम कुम्भकार से चक्रम अस्तु सत्य अत्र एतां प्रहेलिकां पूर्वं पठितवन्तः ते एव जानन्तु इति चिन्तयामि देर् इस् नो अदर् वे टु गेस् दिस् आन्सर् इट् फार् मी इट् इस् वेरि वेरि अन्इन्ट्यूटिव् दिस् पर्टिक्युलर् प्रहेलिका अत्र पर्वताग्रे रथः याति चारियट् इस् मूविङ्ग् आन् द हिल् अण्ड् भूमौ सारथिः तिष्ठति वायुवेगेन चलति परन्तु किं कुत्रापि न गच्छति पदमेकमपि न गच्छति हियर् चारियट् मीन्स् पाटर्स् वील् इट् रोटेट्स् आन् अ हिल् द चारियटियर् स्टाण्ड्स् आन् द ग्रौण्ड् दो इट् रोटेट्स् फास्ट् इट् डस् नाट् मूव् वन् स्टेप् फार्वर्ड् इति अस्तु अत्र समाधानं दीयते पुस्तके एवम् अस्तु उत्तमं वयम् अग्रे गच्छामः अत्र प्रश्नाः सन्ति चेत् कृपया पृच्छन्तु अस्तु अग्रिमा प्रहेलिका अत्र एतद् वस्तुतः उत्तमम् अस्ति उत्तमा प्रहेलिका अस्तु अनुराधा महोदय भवती एतस्य पठनं करोति वा राजन् कमलपत्राक्ष तत्ते भवतु चायक्षयम् आसादयति अक्षयम् आसादयति यत् रूपं करेणुः करणैः विना तत्ते भवतु च अक्षयं लेट् दट् बी नाट् रेड्यूसिङ्ग् उत्तमम् आसादयति यत् रूपं करेणुः मै गाड् वाट् यूसेज् इस् दट् करेणुः करणैः विना वितौट् करणैः इन्स्ट्रुमेण्ट्स् सत्यं करणैः अत्र अहं चिन्तितवान् हस्तम् इति तत्र हस्तः इति परन्तु करणैः करणैः विना इत्युक्ते किम् करः हस्तः सम्यक् करणः अस्तु परन्तु आसादयति आसादयति इत्यस्य कः अर्थः आम् आसादयति इत्यस्य बहवः अर्थाः सन्ति परन्तु लभते प्राप्यते इति अर्थः आसादयति इत्युक्ते मे यु अप्टेन् इति अर्थः अस्तु दिस् वर्ब् हेस् मेनि मीनिङ्ग्स् परन्तु अत्र तु आसादयति अप्टेन् इति अर्थः यत् रूपम् आसादयति करेणुः करणैः विना तत् रूपं भवतु चाक्षयम् यत् रूपं करेणुः करणैः विना आसादयति तत् चाक्षयं भवतु वाट् एवर् यु गेट् करेणुः करेणुः इत्यस्य कः अर्थः अत्र उच्यते करेणु इस् एलिफेण्ट् यत् रूपं करेणुः करणैः विना एलिफेण्ट् वितौट् हेण्ड्स् अथवा अत्र सेन्स् आर्गन्स् इति उच्यते अस्तु प्रायः तत् तत् करणम् इत्युक्ते आर्गन् इति
indriyani iti. What you get yat rupam, what form you get with an elephant without sense organs, may you have plenty of that iti. Atra to anarthaha pratiyate seems like it makes no meaning. That is why it is Prahelika. Satya. And Kamala Patraksha, he says. The one who has lotus petal like eyes. So visually for Vishnu. Lotus eyed king. Oh, may you have plenty. The key is the word karenuhu. Yeah, karenuhu. They have to split that. It plus a plus repa plus a plus nakara plus wo. Uhu. So without ka, ra, ra and na. Yeah. So karanaihi vina means ka, ra, na, vina. Am. So it becomes ayuha, ayu. Okay, so satya bhauta chakshayam. So akshaya ayuhu, right? Ayuhu, ayuhu iti sandhi karanat. That's not easy. Rupam siddham bhavati. So the word means may you live long, O king. Ayuhu asadayati. May you get plenty of ayuhu. May you live long. Tatte bhavatu chakshayam. Who's written this Prahelika? Saapi Prahelika eva. I am not Jani Ma. Astu. Atra. Prahelikasu ekam ekaha upayaha bahutra yaha drishyate kanichana padani tesham artaha bhavet parantu aksharashaha tani padani patamaha chete anyaha artaha agachati. Idanim karenuhu karanaihi vina iti vastutaha karenuhu ityasya ekaha artaha asti parantu aksharashaha vayam kimapi patamaha chet. If we look at it individually letter wise, then we may be able to deduce some other meaning. In many prahelikas it is like that. Astu atra karana iti karanaihi chet. अस्तु एवं अग्रे वयं गच्छामः इदानीं तृतीया प्रहेलिका शैलजा महोदय भवती पठति वा विराजराजपुत्रे यन्नाम चतुरक्षरं पूर्वार्धं तव वैरीणां परार्धं तव संगरे एव किल संगरे संगरे नाम किम् अहमपि न जानामि संगरे कोशे पश्यामि कोशे संगर इत्युक्ते युद्धम् ओ एवम् अस्तु संग्राम काले एवमेवम् अस्तु परन्तु संग्राम संग्राम घ फोर्थ वन कम्स नो द घ महाप्राण घकार या नो नो दैट इज संग दैट इज कम्युनिटी राइट सम दैट संग इज डिफरेंट आई थिंक हां संग्राम युद्ध अल्प प्राण संग्राम अल्प प्राण अपि युद्धम्
विराज राज पुत्रारे हे विराज विराज इत्युक्ते वीति पक्षी पक्षीनां राजा गरुडः अस्ति विराज राज गरुडस्य राजा अस्ति विष्णुः विष्णोः पुत्रः मन्मथः अस्ति मन्मथस्य अरिः शिवः अस्ति विराज राज पुत्रारेः यन्नाम चतुरक्षरम् तस्य नाम चतुरक्षरम् चत्वारि चत्वारः अक्षराः सन्ति तस्य शिवस्य नाम पूर्वार्धं तव वैरीणां प्रथम द्वितीय अक्षर अक्षरे भवतः शत्रूणां परार्धं तव सङ्गरे तृतीय चतुर्थ अक्षरे भवतः कृते सङ्ग्रामयुद्धे इति मृत्युञ्जयः इति मन्ये तदपि शिवस्य नाम मृत्युः तव वैरीणां कृते भवतु जयः भवतः कृते भवतु अस्तु मृत्युञ्जयः मृत्युः अस्तु पूर्वार्धं तव शत्रूणां तव शत्रूणां कृते मृत्युः भवतु भवतः कृते जयः भवतु सङ्गरे जयः सङ्गरे आं जयः भवतु उत्तमम् उत्तमम् अस्तु धन्यवादः अग्रिमां प्रहेलिकां वयं पठामः भाग्या महोदय भवती पठति वा प्रायः अस्तु एतां प्रहेलिकां वयं कक्षायाम् अपि कृतवन्तः चिन्ता नास्ति पुनः पठामः प्रायेण नीचलोकस्य कः करोतीः गर्वताम् आदौ वर्णद्वयं दत्वा ब्रूहि के वनवासिनः प्रायेण नीचलोकस्य कः करोति इह गर्वताम् व्हाट इज गर्वताम् प्राइड प्राइड प्राउड पीपल्स ओ गर्वम इज इट गर्वम गर्वस्य भावः अमंग garvata is garva se people who are proud being pride of people who are proud is or haughtiness or yeah kasya vibhaktehe rupam shashti na garvata is the noun garvatam is dvitiya vibhakti no गर्वतम षष्ठी गर्वस्य भावः गर्वता ओ ओके गर्वता गर्व तर्हि एतस्य अन्वयः कथं भवति अर्थः सम्यक् न भवति गर्वतां षष्ठी भवति चेत् अर्थः सम्यक् भवति प्रायेण नीचलोकस्य कः करोति शब्दः गर्वतां नीचलोकस्य गर्वतां करोति तादृशं भवति नीचलोकस्य गर्वतां कः करोति कः करोति गर्वतां कः गर्वतां नीचलोकस्य द्वितीया एव भवेत् द्वितीया एकवचनम् इति तदपि गर्वता गर्वस्य गर्वता आमामां लैक् ममता लैक् ममता कः गर्वस्य नीचलोकस्य गर्वतां करोति कः नीचलोकस्य गर्वतां इह करोति नीचलोकः तु अधः कुत्रापि अन्यत्र अस्ति पातालः कुत्रापि अस्ति परन्तु नीचलोकस्य गर्वताम् इह इत्युक्ते अत्र कः करोति इति अस्तु
अनन्तरं भाग्य भगिनी भवति भारते अस्ति वा पाताले अस्ति वा भारते अमेरिका पाताल अस्ति वा आमां प्रायेण नीचलोकस्य कः करोति ह कर्वताम् सो लोक इति अहं मन्ये पीपल् पाताललोक पीपल् पीपल् नाट् not world as world, nichalokasya world. Oh, inferior man nichalok inferior inferior people loka people loka okay ado varna dvayam dattva bruhike vanavasinah so in the beginning two varnas were given and who varna dvayam let प्रथमम् अत्र नीचलोकस्य गर्वतां कः करोति What makes them pride? Hmm. See, what makes them haughty? Vidyagarvam, dhanagarvam, yavanagarvam. Like that, so many garvams are there, you know. Satyam. They are proud, atratu, haughtiness. Atratu dhanagarvam iti svikurmaha. Dhanam ityasya ekam pariyaya padam asti. Pariyaya padam. Astu prayaha bhavantaha. Yeah, I'm reading the answer. Raha is where. No, Astu, Raha. Atra Raha shabdasya rupani kani tasya pratipadikam kim? Vastutaha aikaranta shabdaha asti. Rai iti. Rai, Rayau, Raha, Rayau, Rayaha, Aikaranta Shabda, Rai iti, kila? Pullinge. Pullinge. Raha is a Prathama Vibhakti. Raha eva. दुर्वास रै रै इति स्त्रीलिङ्गे अपि अस्ति तत्र राह रायौ रायः रायं रायौ रायः अस्तु ओ माय गॉड सुपर शंकरी शैलजा जी आम आम अत्र ऐकारान्त शब्दः भवन्तः प्रायः अकारान्त इकारान्त उकारान्त ऋकारान्त शब्दानां पूर्वं पठनं भवेत् परन्तु ऐकारान्त शब्दः अस्ति इति अहमपि एतस्मात् पूर्वं न ज्ञातवान् एकवारं भवान् पृष्टवान् वर्गे बट् नन् आफ् अस् गेव् द आन्सर् नन् आफ् अस् ऐ डिडन्ट् गिव् द आन्सर् ऐ डिड् नाट् नो देन् ऐ फर्गॉट् अस्तु आम् रई इति अस्तु राहा इति धनम् राहा इति शब्दस्य आदौ वर्णद्वयं दीयते चेत् वनवासिनः इत्यस्य पर्यायपदं प्राप्यते satyam satyam shabara. Even that word I didn't know shabara I don't know this is hard astu etat prayah vayam kim dine dine samskritam vadamah chet etana sarvana shabdana vayam janiyama parantu
Shabaraha hunters. There is another Subhashitam related to Shabaraha. I'm trying to remember. Parantu Vidani. Vismarami. Atatra. Astu. Ekanmasham. Shabari came from Shabara. Satyam, Satyam. Atra, Pashyantu. Atra, Praha etadapi bhavantaha purvam patitavantasyuhu. Astu bhagya mahade bhavatyeva etadapi patatu. Vane charamaha. Vasu chaha ramaha nadi saramaha na bhayam smaramaha itivate rama padanu shangat muktim gata yatra vane kirataha. Oh, astu atra. Okay, the wording is a bit different. Pariche pustake asti. Parichay pustake asti va. Because we just now wrote the exam, no? Astu. Oh, really? I don't remember this. Vanecharamasti. It is there. Praha padani bhinna rupesha dattani santi tatra. Parantu atra vane charamaha kirataha ityukte shabaraha atava hunters. Astu evam va. Astu kirataha kim vadanti te vadanti vane charamaha vane atanti iti artaha vasu cha aharamaha vayam kim vi eat take no aharaha iti nasti atra aharati ityukte rob or take away forcibly iti artha apaharati tatha nadihi taramaha vasu is world, right? Vasu is nadi. Wealth prithvi wealth, yeah. Okay. earth nava earth, right? Na atra maybe tu, here it is wealth wealth astu I have earth api earth api bhavet parantu atra wealth bhayam na smaramaha aharamaha means anayamaha. Okay. Kutra dattamasti aharamaha anayam na vastutaha aharamaha iti in per my understanding it means to steal or rob. Steal hru kri harane iti na bhayam smaramaha iti Irayant astu, the way I read it was iti irayantaha vane shabaraha muktim gataha iti astu parantu artaha samanaha eva iti eva te rama padanu shangat. What is rama padanu shangat? Due to the third quarter is different. Third quarter is different. Astu amam. Yeah. Rama pada anushangat. Anushangat iti te sambandaha. Sambandat iti chintayitum shaknumaha. Rama padasya anushangat. Atra anushangaha. Siya kahartaha. Astu anushangai association with iti chintayitu. Muktim gataha kirataha. Kirataha shab. Astu vane kirataha muktim gataha yadyapi kirataha vane charamaha vasu chaharamaha nadi staramaha nabayam smaramaha iti te vadanti tatra
प्रत्येक भागे रामः इति शब्दः अस्ति रामः रामः इति रामः स्मरामः रामः अतः रामशब्दस्य सम्बन्धात् ओके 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 वेरी नाइस मुक्तिं गता मुक्तिं गता ओके किराताः अत्र शबरे इति नास्ति किराताः एव अस्ति किराताः सत्यं सत्यं बट इट मीन्स द सेम पर्याय पदम् पर्याय पद हंटर्स अथवा ट्राइबल पीपल तथा अस्तु वाल्मीकि मरामरा एवं उक्त्वा महान कवि गता महान कवि गता सत्यम सत्य अस्तु इदानीं वनवासिन अस्तु एतद्वयं समापितवन्तः अग्रिमा प्रहेलिका शारदा महोदय भवती एतद् पठति वा राज्ञः सम्बोधनं किं स्यात् सुग्रीवस्य तु का प्रिया अधना अस्तु किम् इच्छति इच्छन्ति आर्तैः किं क्रियते वद राज्ञः सम्बोधनं किं स्यात् राजन् सत्यं परन्तु अत्र अन्यः शब्दः अभिप्रेतः प्रवेशपुस्तके अस्ति एवं वा अत्र राज्ञः सम्बोधनं देव इति चिन्तयन्तु अस्तु राजन् अपि सम्यक् एव देव इति चिन्तयन्तु देवताराधनं तत्सर्वं आहत्य देवताराधनम् इति देवताः देवतानाम् आराधनम् इति अस्तु आर्तैः आर्तैः किं क्रियते आर्ताः इत्यस्य कः अर्थः आर्ताः दुःखिताः आर्ता जिज्ञासु भगवद्गीतायाम् इच्छन्ति आर्ता जिज्ञासु अण्ड् अर्थार्थी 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 ज्ञानीच सत्यं शैलजा महोदय भवती किम् उक्तवती धर्मार्थ काम मोक्ष इति अस्ति किल पुरुषार्थं ये इच्छन्ति विषण्णा शिथिलास्य भीता गोत्रा व्याधिषु सङ्कीर्त्यरा नारायण शब्दमात्रं विमुक्त दुःखा सुखिनो भवन्तु तत् अस्तु अस्तु तत् आर्ताः पिताः दुःखित एकनिमिषः अस्तु बट दट अर्थ इज डिफरेंट धर्म अर्थ नॉट धर्म अर्थ दट इज दट इज अर्थ नॉट अर्थ अत्र पश्यन्तु आर्था विषण्णा शिथिलाश्च भीताः एवं गोरेषु अत्र आर्त किं विष्णुसहस्रनामस्तोत्रे अस्ति एषः श्लोकः आर्ताः आर्ताः इत्युक्ते ये दुःखेन पीडिताः दुःखिताः शिथिलाः येषां शक्तिः नास्ति भीताः ये ये भयम् अनुभवन्तः ते व्याधिषु घोरेषु व्याधिषु ये वर्तमानाः हु आर् वेरि इल् नारायणशब्दमात्रं सङ्कीर्त्य ते सुखिनः विमुक्तदुःखाः भवन्ति अस्तु केचन एतद् भवन्ति इति वदन्ति केचन भवन्तु इति वदन्ति अहं द्वयमपि दृष्टवान् विमुक्तदुःखाः सुखिनो सुखिनः भवन्ति इति तथापि जस्ट् बै द अटरन्स् आफ्
नारायण शब्द मात्र मात्रम इति इत्युक्ते ओनली केवलम नारायण शब्दम इति संकीर्त्य वन आई विल गिव वन क्वेश्चन कैन यू राइट द मीनिंग इन इंग्लिश एंड गेट द प्रॉब्लम सॉल्वड हां सत्यम अत्र पुस्तके तु आंग्ल भाषायामेव लिखितमस्ति सर्वाणि उत्तराणि अस्तु अग्रे गच्छामः अग्रिमा प्रहेलिका का इति अद्य उमा मीनाक्षी महोदय आगतवती नमस्काराः भवती श्रोतुं शक्नोति वा धन्यवादः नमो नमः नमांसि I did not want to disturb you in middle class that's why I said because you had written 7:15 So I logged in at about 7:10 to see the class was already going on. Oh yeah. Samyatam astu. Bhavati etat patitum shaknoti va atra prahelika. Bahu laghu asti atah kashtam anubhavami. Evam va astu kinchit brihati karami idanim. Pujayam kim padam proktam. किं वा पुरुषवाचकं क आयुधतया ख्यातः प्रलम्बासुर विद् विद् किं तत्र लिखितं शः अस्ति विषः अस्ति विद्विषः विद्विषः ओके कः आयुधतया ख्यातः परशुरामः अस्ति पूजायां पदं प्रोक्तम् So, in the pujas, what is the word that is said? Kimva purushavachakam. Is This also we discussed in class. Satyam. It's already done. But none of us remember, don't worry. Chintamastu. Except for Hayavad Mahode. न अहमपि एतत् रिवैस् कृतवान् अद्य पुरुषवाचकम् ऐ थिङ्क् इट् इस् सम् अप्रोप्रियेट् वर्ड् आर् गुड् वर्ड् आर् समथिङ्ग् लैक् दट् आम् सत्यं क आयुधतया ख्यातः One is Parashuram, maybe another one is Balaram, because they both are associated with one is the plow, the other one is the gadda. Axe, right? Parashuram. Satyam. Pralambasura Vidvishaha. Pralambasura Haiti. Parashurama Halaha. Halaha. No, Halaha. Balaramaha. बलराम हलतरः इत्युक्ते बलरामः एव किल परशुरामः अपि परशुरामः एक्स् परन्तु बलरामः तु प्लौ प्लौ इति हलः गदा आल्सो ओके He only taught Gada, he was a Gada teacher for Duryodhana. Yeah, that is why I remember Gada. Yeah. But, yeah. Oh, but, yeah. Halatara, I think, is Balarama. His main ayudam is Halaha. Yeah. Yeah. Astu. Atra punaha. Prayaha vayam etat sarvam na jani maha. Yataha ye... एतेषां शब्दानाम् उपयोगाः इदानीं तत् न क्रियन्ते एकनिमिषम् अत्र अमरकोश अस्तु पश्यामः भवन्तः जानन्ति अमरकोशः नाम किम् इति अमरकोशः थेसारस् पर्यायपदानि दत्तानि प्रायः इदानीमपि गुरुकुलरीत्या ये पठन्ति ते तु अमरकोशं सम्पूर्णं
kantasti kurvanti. It takes around probably several, maybe 6, 7, maybe 10 hours to recite entire Amarakosha. Parantu te tat kurvanti. Tade ashtadhyayim api kurvanti. Atra pashyanti chete jananti atra kutra balarama. Amarakoshah api idanim ashtadhyayi.com madhye yojitamasti. Tatra api anvishkata. तत्र कोशान्वेषणम् इति अस्ति किल कोशान्वेषः तत्र इदानीं तत्र टैप् करोतु सर्च् अमरकोशः आप्टे सर्वमपि तत्र इदानीं योजितमस्ति एवम् एवम् उत्तमम् आल् डिक्शनरीस् इन्कार्पोरेटेड् उत्तमं बहु सम्यक् अस्तु अत्र पश्यन्तु बलरामः अत्र कालिन्दि अत्र पश्यन्तु सीरपाणिः इति तस्य एकं नाम अस्ति सीरपाणिः सीरः नाम प्लौ हलः अत्र तु सः एव शब्दः अभिप्रेतः अनया प्रहेलिकया सः अपि शब्दः अभिप्रेतः अपेक्षितः सीरः इति पदम् सीरः आक्स् इति पदं पूजायां किं पदं प्रोक्तं प्रायः पूजायां तु शुभं तथा पदानि सन्ति अत्र तु सु इति पदं सु इति गुड् इत्यस्मिन् अर्थे अपि च पुरुषवाचकं पुरुषाणां कृते एकः शब्दः इति चेत् ना इति ना वा न वा नृ अपि अस्ति नृ अपि अस्ति नृ अपि अस्ति ना अपि अस्ति एवम् अस्तु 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 अहं नृ एव ज्ञातवान् ना इति अस्तु इतोपि एकं पदम् अस्ति एतस्य शब्दस्य रूपाणि कीदृशानि भवन्ति मा ना नरौ नरः ना नरौ नरः नरं नरौ नरु ना इति प्रथमा एकवचनं प्रथमा एकवचनं अस्तु उत्तमं नृ शब्दस्य नरः एकवचनं ना बहुवचनम् अस्ति वा नरः नरः बहुवचनं ना नरौ नरः ना नरौ नरः अस्तु अस्तु नरं नरौ नृन् नृन् अस्तु अहं स्मरामि आदि शङ्कराचार्येण विरचितेषु बहुषु श्लोकेषु नृणां तथा रूपाणि आगच्छन्ति हि यूसेस् दिस् ना आर् नाट् उत्तमम् अस्तु सु प्रातिपदिकं किम् अस्ति प्रातिपदिकं नृ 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 ह्रस्वऋकारः पिता पितरौ पितरः तथा ऋकारान्तः एवम् सीरः प्लौ एतान् सर्वान् शब्दान् सङ्गृह्णीमः चेत् सुनासीरः इति आगच्छति वस्तुतः प्रायः कोऽपि एतादृशं न जानन्ति अस्तु पण्डिताः एव जानीयुः वयं तु न जानीमः परन्तु परीक्षार्थं वयं जानीयामः सत्यं सत्यं सुनासीरः सुनासीरः इत्युक्ते इन्द्रस्य एकं नाम अत्र answer all these three questions in a single word astu prayaha the answer to all of these could be indra also pujayam kim padam proktam kim va purushavachakam kaha ayudataya khyatah evam parantu atra pralambasura astu vidvishah astu satya
परन्तु अत्र पश्यन्तु इन्द्र इन्द्रो मरुत्वान् मघवा अत्र अहं स्मरामि असुनासीरः अत्र वृद्धश्रवाः असुनासीरः तस्य एकं नाम अस्ति वृद्धश्रवाः So each one of these words has a meaning. It is not simply a word. Even the word Indra has a particular meaning. Tat sarvam vayam. Amarakoshasya kamapi kaksha kasyamapi kakshayam patamaha cheta janima. Astu, yevam. Astu, agre vayam katsama. What is the meaning of higher words? Your name? Oh, mama nama vastu. Mama nama vastu taha. It is a little changed version from the original name, which is Hayavadana. Haya is horses, right? Horse. Satyam. Hayagriva. Tatra Hayasya Vadanam Iva Vadanam Yasya Saha Haya Vadanaha Iti Uchyate. He who has a face like a horse. Haya Grivaha Nama, he who has a neck like horse. Neck like a horse. The shlokam is there, no? Jnanandamayam Devam Nirmala Spatikakrutim Adharam Sarvam Jnanam In Vaishnava temples you have that Haya Griva thing. God for learning. So that has been changed to however. That's why you are teaching us. Astu. Agrimam prahelikam vayam patamaha. Oh, esha prahelika api. Uttama asti. Astu idanim kopi kaksham yojitavan va atra ekam blank screen pashyam. Astu kahava ka Parameshwaran mahodaya. Parameshwaran astu prayah saha idanim eva yojayati. Astu. Parameshwar Mahode Namaskaraha Bhavan Shrotum Shaknotiva. No, Namaskaraha Dani Agadavan Shamyadam. No, Chintamastu. Atravayam Prehelikaha Patamaha, Yetam Prehelikam Patativa, Apichatasya Artam Patativa. Ahambam Param Prame Praiva. Praheliga, Vishagravasi Nacha, Pashijadi. Trinam Chasaya Nacha Raja Yogi. Apita Varnona Nacha Hema Daduhu Adasan Tamraha Surasa Surasaha Kayeshaha Atra Apita Varnaha Apita Varnaha Pita Varnaha is yellow, right? Satyam Apita Varnaha Itukte Sarvatra Pita Varnaha Fully. Astu Vrikshagravasi Nata Nacha Pakshi Jati Natasya Kahartaha. Vishay Vasadi Parandu Pashinasti. Astu Trinam Chaya Shaya Trinameva Kaja Yogi Nasti Apita Varnaha Natu Hema Dadu Hema Dadu to take him. Metal gold, right? Gold. Suvarnaha. Sarani gold nasti. Adasta tamraha. Tamra varnaha. Surasaha. Saesha. Pala palam yadiva. Satyam. Palam mango fruit, huh? Amraha. Ta amraha. Iti adaha. Adaha cha ta. Ataha cha. Tamraha surasaha surasaha with surasaha
आंसर मध्ये आम्रः इति लिखितः दोषः प्रायः सत्यं सत्यं वस्तुतः आम्रः इत्युक्ते आम्रवृक्षः तत् सत्यम् आम्रम् इत्युक्ते फलं वा फलं सत्यम् अस्तु परन्तु तदेव सर्वत्र पनसः इत्युक्ते पनसवृक्षः पनसम् इत्युक्ते पनसफलं नारिकेलः इत्युक्ते नारिकेलवृक्षः नारिकेलम् इत्युक्ते नारिकेलफलं नूतनविषयः धन्यवादः अत्र तु पोयटिक् लैसेन्स् इति चिन्तयितुं शक्नुमः अस्तु राजयोगी इत्युक्ते ये सर्व यः सर्वं त्यक्तवान् अस्ति सो हि देन् हि स्लीप्स् आन् द ग्रौण्ड् किल तस्य शय्या तु तृणिः एव इति तृणम् आम्रफलं पतति चेत् तृणे एव शेते किल अतः तृणं च शय्या परन्तु राजयोगी नास्ति आपीतवर्णः न च हेमधातुः इति It resides in a tree, not a bird, sleeps on grass, yet not a yogi, yellow, not gold, but delicious copper. Atra, atascha tamraha. Attaha should be literally interpreted as ataha. Takaraha, takaram vihaya, iti artaha. Takaram vihaya. Atra tamraha iti asti. Tamraha iti asmat shabda. शब्दात् वयं तकारं निष्कासयामः चेत् आम्रः इति अवशिष्यते एवम् आम्रः मेङ्गो फ्रूट् हियर् द वर्ड् अतः हेस् टु मीनिङ्ग्स् देयरफोर् एण्ड् विदौट् आम्रः मैनस् त इस् आम्रः इति अस्तु वयम् अन्तिमां प्रहेलिकां पठामः अस्तु इदानीं कः वा का हा हेमा महोदय भवती कृपया एतां प्रहेलिकामपि पठतु एकनिमिषम् अपूर्वो अयं मया दृष्टः कान्तः कमललोचने शोन्तरं यो विजानाति स विद्वान् न अत्र संशयः कान्तः कमललोचने इति सम्बोधनं कमललोचने अपूर्वः अयं मया दृष्टः कान्तः दिस् पर्सन् इस् अयम् इत्युक्ते एतत् इट् केन् बि अ पर्सन् इट् केन् बि एनिथिङ्ग् ओके ओके ऐ हव् सीन् दिस् वन् इट् इस् अपूर्व इट् इस् अपूर्वः अपूर्व नूतनं ऐ मीन् नूतनं कान्तः शो अन्तरं यो विजानाति स विद्वान् न अत्र संशयः अन्तरे यो विजानाति शो इस् देर् अन्तरं यो विजानाति शो अस्ति उस्मे ऐ मीन् तस्मिन् तस्मिन् अपूर्ववर्णः अस्ति का अन्तवर्णः अस्ति का अन्त अशोकः अपूर्वः
शोक सत्य स विद्वान न अत्र संशय भवती विद्वान ओ हु आर इज वेक सो वी आर ऑल विद्वान्स सत्य सत्य यः एतत् जानाति सः विद्वान् इति वस्तुतः वेन् देर् इस् गृहेरिका वित् ओन्लि त्री पार्ट्स् देन् यूशुअलि द फोर्थ् पार्ट् विल् बि सम्थिङ्ग् लैक् दिस् जस्ट् फिल्लर् फिल्लर् यः जानाति सः विद्वान् इति शो शो ऐ थिङ्क् देर् इस् अ डिफ़रेण्ट् मीनिङ्ग् फार् दिस् शोन्तरं शोन् अस्तु न स्मरामि परन्तु कुत्रापि पठितवान् आसम् अस्तु अत्र तु शो इन् द मिडल् इति ते वदन्ति शो अन्तरं यो विजानाति शो अन्तरं कः जानाति शो मध्ये अस्ति इति पूर्वः पूर्वे अ अस्ति इति अन्ते क अस्ति इति कोऽपि जानाति सः विद्वान् उत्तमम् अत्र Ashoka kaha iti. Thing which I have seen is Apurva, Kanta, the letter show is in between them. Answer is Ashoka. That's the name of the tree which he saw. Yeah. Astu. Kamala Lochane is a filler. A filler. Just to confuse. Filler na tatra. Tatra. Sambodhanam. Sambodhanam kila. Sambodhanam. कमपि उद्दिश्य प्रहेलिकां वदामः कान्तः इति सम्बोधनं नास्ति कमललोचने कमललोचने अपूर्वः अयं मया दृष्टः कान्तः ओ ब्यूटिफुल् लेडि ऐ सा दिस् पर्सन् like that it goes kantaha I saw this this one I am my drishta kantaha drishtaha I saw a kantaha drishtaha uttama astu the kantaha is a visheshanam is for that no I didn't get the meaning ji how was kamala lochane iti kamala lochane iti sambodhanam prithak vakyam hey kamala lochane मया अपूर्वः कान्तः अयं दृष्टः मया अपूर्वः यूनिक् कान्तः लव्लि मया अयम् अपूर्वः कान्तः दृष्टः I am see I saw this lovely and unprecedented thing shantaram yaha vijanati saha vidvanata sanchaya so astu uttamam itopi prahelika santiva o itopi eka prahelika asti ka अस्तु शैलजा महोदय भवती एतां प्रहेलिकां पठति वा मुखमध्ये अस्ति आम् आम् यजमानेन कः स्वर्गहेतुः सम्यक् विधीयते विहायाद्यन्तयोर्वर्णौ गोत्वं कुत्र स्थितं वद यजमानेन कः स्वर्गहेतुः स्वर्गस्य कारणं किं भवति यज्ञः भवति किल यजमानेन कः स्वर्गहेतुः सम्यक् विधीयते सम्यक् अविधीयते इति चिन्तयामि सम्यक् विधीयते सम्यक् विधीयते सम्यक् यज्ञं कुर्मः चेत् स्वर्गं गन्तुं शक्नुमः किल तादृशं विहायाद्यन्तयोर्वर्णौ गोत्वं कुत्र स्थितं वद विहायाद् अन्तयोः वर्णौ
अंतिम वर्णः विहाय आद्यन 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 आद्यन्त वर्णो विहाय अंत वर्णः विहाय गोत्वं कुत्र स्थितं वद याग विधिः इति अस्ति अत्र आदिवर्णः अन्तिमवर्णः विहाय इत्युक्ते गवि इति भवति गोत्वं गवि भवति गो इति कौनस् इस् इन् द कौ रैट् कौनस् गवि गो शब्दस्य सप्तमी एकवचनं गवि गोत्वं कुत्र स्थितं गवि गविस्थितं गविस्थितम् अस्तु आङ्ग्लभाषायां वयम् अनुवादं कर्तुं न शक्नुमः कौनस् इस् इन् द कौ इट् सौण्ड्स् वेरि स्ट्रेञ्ज् परन्तु एवं यागविधिः इति अस्ति आदिवर्णः अन्तिमवर्णः धिः आदि अन्तौ विहाय इत्युक्ते मध्ये ये अक्षराः अक्षराः सन्ति गवि इति अतः गोत्वं कुत्र स्थितं गवि इति उत्तरम् यावर्णः या अन्तिमवर्णः दिः स्वर्गहेतुः स्वर्गं किं कुर्मः यागविधिः विधिवत् यागं कुर्मः चेत् स्वर्गं गन्तुं शक्नुमः That vidhi is added from, it's not added. It's Samyak vidhiyate. Astu, what is vidhiyate ityukte prescribed, ordained, required by law iti arthaha. We have to do the rituals according to the way it is prescribed in Vedas and all, right? We cannot just do any, like any way we want. We have to do it in the okay, so yajamanena kaha swarga hetuhu samyak vidhiyate. Okay, so that is yaga vidhihi. Okay, that. So what is prescribed by the yajaman, right? By the yajaman. Vidhihi nama, the way of doing it. Yaga vidhihi. Yaga vidhihi. Swarga hetuhu. अथवा the doing the yagas that are prescribed iti arthah sacrificial rites adyantayoh varnau vihaya kaya excluding the adyantayoh varnau vihaya gotam kutra astu yero Uttamam, leaving the first and last, we get gavi, which means in the cow. Attributes of a cow can be found in the cow only. Asked. Exactly. Cowness is in the cow. Beautiful, isn't it? Cowness. Cowness. Astu. Idanim, vayam kim kurmaha, aham ekam vaktum ishtavam. Atra. Ekaha. ओ इतोपि एका प्रहेलिका अस्तु भाग्या महोदय भवती एतद् पठतु काकान्ता कालियारातेः पुनरर्थे किमव्ययं किं वन्द्यं सर्वदेवानां फलेषु किमु सुन्दरम् काकान्ता कालियारातेः कालियाराते वाट् इस् दट् मीन् अस्तु अहं परन्तु पदच्छेदं
Kali Arate is Vishnu, right? Kali Arate, Kali Arate. Satyam, Satyam. Okay. Because Ari, right? He's the Ari of Kaliya. Kaliya Rathya is Vishnu, of Vishnu. Kakanta, who is the wife of Vishnu, right? Punararthe kim avyayam. Punar ityasmin arthe avyayam. Pariyaya padam kim? Punaha. Punaha. Amam, punaha iti punar. Parantu tasya ekam pariyaya padam kim iti prashnah. Tu, is it? Oh my god. Chinta mastu, agrimam bhagam pashyamaha. Kim vantyam sarva devanam. Atra vandyam, vandyam iti chete vandaniyam iti arthaha. Prayah tatra yat nyat kyach iti bahavaha pratyayaha santi. Ante kim bhavati, the letter ya gets appended to the word. Patya, nyeya, peya, yavam. Patya ityukte that which has to be read. Ityukte pataniya ityapi samanaha arthaha eva. Peya, that which has to be drunk, that which should be drunk. Tata vand, vandya ityukte that which should be worshipped iti arthaha. Vandaniyam ityapi chintayitum shaknumaha. Kim vandyam, kim vandaniyam. Sarva devanam vandyam kim. Vandaniyam kim. Phaleshu kim? Sundaram. I don't know this. Okay, I'm just looking at the answer. Atra, Ma is... Those first three form some word that means a fruit. Satyam. Some kind of fruit, right? Kanta. Fruit. Lakshmi is also called Lakshmi. Ma. Madhavaha. That is why Vishnu is Madhavaha. Ma is Lakshmi. Satyam. Atra, atrapi agachati. Indira Loka Mata Davaha itukte ma davaha itukte kim davaha is consort or davan means husband husband davan is husband okay madhava ma iti lakshmi ityasyah ekam padam asti ma iti asmin Asyam Prahelikaya Ma iti Pratamasya Bhagasya Uttaram. Anantaram Punar Arthe Avyayam. Tu. Atratu Tu iti Dattamasti. Tu iti Punar iti Asmin Arthe Priyuchyate. Sarvadevanam Vandyam Lingam. Vandyam Lingam Asti. Kim Vandyam tasmat nyayate napumsaka linga shabdam iti vandyam yam satyam atra kaha vandyah iti na uchyate kim kim vandyam atah napumsake uttaram bhavet iti linga astu matu lingam aham api na puram na shrutavan we did not know. Actually, when doing puja, we name all the fruits. I don't know. For Ganesh Chaturthi, we keep Goa fruit. But I came to know that Matulingam, in this book, it is given as guava. But when I search, it gives a citrion fruit. So it's like... Citrion. It is not guava. It is like comes in the family of... citron. But in Malavika Agni Mitram, for the pomegranate also they call it a citrian fruit. So actually, madulam is what we call pomegranate.
Matula. So this could be pomegranate also. This makes sense. In Malvika Agni Mitram, there it says, you know, to see go and see that learned person, she says that she has to take a fruit. So she takes a citrion fruit is the meaning given, but actually it is madulam param, that pomegranate. Oh, then madulingam is not guava. Then must be guava, pomegranate. Pomegranate. Correct. How did that become lingam? How did the answer become lingam? Is there any things that I've proved? Kim vandam sarva devanam. Shiva lingam. Sarva devanam kim vandam. Shiva lingam iti. Tasya lingam iti. It can be any answer. Can be that. I won't agree. I won't agree to this answer. For this, unless you know the answer, unless you know the answer, you can't go and decipher it. It has to be a neutral gender word. It has to be a neutral gender word. Napumsaka linga. Padam. Mahadevasya neuter, but then you won't think of lingam, right? Okay. When you say Kim, you don't think of lingam, you think of the people. Has confused himself and he is confusing us also. Okay. Astu uttamam. Astu prayaha sameha jataha parantu aham ekam vaktum ishtavan. Prayaha aham idanim prichami. अग्रिमे वर्गे तस्य उत्तरं वयं पश्यामः वयं गत कक्षायां तु अस्तु कक्षाद्वये वयं लकाराणां विषये पठितवन्तः आस्म लकाराणां विषये किञ्चित् प्रकटी करोमि अत्र वयं लृट् लकार लकारस्य पर्यन्तं सोदाहरणं दृष्टवन्तः अनन्तरं तु बहवः लकाराः सन्ति लिट् लृङ् लुट् लुङ् लेट् एतेषां सर्वेषामपि वयं दीर्घतया पठिष्यामः प्रायः अग्रिमेषु वर्गेषु परन्तु इदानीम् अहम् एकं प्रश्नं पृच्छामि अत्र आङ्ग्लभाषायाम् एषः प्रश्नः आङ्ग्लभाषा भाषामनुसृत्य एकं प्रश्नं पृच्छामि अहं वाक्यद्वयम् अत्र लिखामि आङ्ग्लभाषायाम् अहं वाक्यद्वयं लिखामि किमपि इफ् ऐ वर् यु किमपि करोमि इति प्रथमं प्रथमं वाक्यम् एतद् द्वितीयं वाक्यं तु एवम् इट् इस् इम्पार्टेण्ट् दट् यु बी हियर् आन् टैम् अस्तु दीस् टु आर् राण्डम् सेण्टेन्सेस् परन्तु अत्र पश्यन्तु वर् इति इत्यस्य धातोः उपयोगः अत्र तु बि इत्यस्य धातोः उपयोगः अत्र पश्यन्तु इदानीम् एतद् प्रायः वयं वयं तु इदानीं भूतकाले वदामः चेत् ऐ वास् इत्येव वदामः न तु ऐ वर् तथा वर्तमानकाले तु यु आर् इति वदामः न तु यु बि परन्तु अत्र बि इति अस्ति वर् इति अस्ति अस्तु किमर्थम् इति चिन्तयन्तु
किञ्चित् चिन्तयन्तु अस्तु लकाराणां विषये कोऽपि सम्बन्धः अस्ति अतः एव अहं पृच्छामि दिस् नाट् अ वेरि राण्डम् क्वश्चन् बट् इट् विल् होप्फुलि हेल्प् टु एक्स्प्लेन् सम् कान्सेप्ट् अबौट् लकारास् दट् ऐ वाण्टेड् टु हैलैट् अग्रिमे वर्गे वयम् एतद् पश्यामः परन्तु किञ्चित् चिन्तयन्तु किमर्थम् अत्र इट् इस् इम्पार्टेण्ट् कण्डिशनल् दट् इफ् इस् कण्डिशनल् दट् इस् वै दट् वेर् परन्तु अत्र तु इफ् इति नास्ति इट् इस् इम्पार्टेण्ट् दट् यु कम् हियर् यु बी हियर् एवम् अपि च इतोपि एकं गाड् ब्लेस् यु अत्र प्रायः गाड् ब्लेसेस् इति भवति यदि सः अनुगृह्णाति तर्हि देवः अनुगृह्णाति इति वयं वदामः परन्तु अत्र गाड् ब्लेस् यु इति किमर्थम् अस्तु इति चिन्तयन्तु अग्रिमे वर्गे वयं पठामः दिस् इस् लिङ्क्ड् टु लकाराणां विषये अहम् अग्रिमे वर्गे वदामि अस्तु एतेन इदानीं समयः जातः एतेन वयं कक्षायाः समापनं कुर्मः अहं मङ्गलश्लोकं वदामि तदनन्तरं प्रश्नाः सन्ति चेत् कृपया पृच्छन्तु अस्तु ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ अस्तु सर्वेषां धन्यवादाः धन्यवादाः इन् द फस्ट् प्रहेलिका इट् इस् वायुर्वेगेन ओर् वायुवेगेन वायुवेगेन Air should not come. Samasta padam, vayu vega. But then Mrityunjaya has a... It's not a samasta padam. It is. Tatpada... Tatpada sama... Samasta padam, it is a tatpurusha only, right? It is a tatpurusha. No, upapada tatpurusha. Upapada tatpurusha, it is called. Why there is a in between Mrityu and Jayaha, but Vayu again does not have an ear? Is my question correct, first of all? Vayu is the Prativadikam, I guess, right? Vayuvegena samasapadam. Okay, but Mrityunjaya will, for ease of pronunciation, probably they have added a anuswaraha in the middle, maybe. Definitely it sounds beautiful when you sing Mrityunjaya. Prayaha bhavet. Idaniam Vishwamitraha iti asti kila. Tatra विश्वस्य अमित्रः इति नास्ति परन्तु उच्चारणस्य सौलभ्यार्थम् इति चिन्तयितुं शक्नुमः विश्वामित्रः इति एवम् आम् तथा भवेत् उत्तमम् अस्तु अहमपि न जानामि अहमपि पश्यामि प्रायः शैलजा महोदय जानाति न अहमपि पश्यामि अस्तु शैलजा महोदय किमर्थं शाटिकां धरितवती वाट् डू यू से भाद्रपद शुक्रवारम् अतः वा सुन्दरी अस्ति अहं दुर्गासप्तशतीं पठामि जनवरि पर्यन्तं चलति प्रतिदिनं सो बीङ्ग् इन् अमेरिका डूइङ्ग् आल् दट् इस् गुड्
पाताले महकिला था पाताल दे दिल है हिंदुस्तानी एंड यू गाइस शुड कम बैक एनीवेज थैंक यू फॉर एवरीथिंग धन्यवाद थैंक यू अस्तु मुद्रण आरोपण करो आम आम अहम बहिः कक्षाः मुद्रणं न आरोपितवान् अहं निश्चयेन करिष्यामि करोमि अस्तु धन्यवादः अस्तु धन्यवादः